त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं फलमिदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवहर्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्भरातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वमानन्दमयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तद्यो जायते सर्वं जगदिदं त्वयि ततिष्ठति सर्वं जगदिदं त्वयि लयविष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारियात्मधारी त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं गुणत्रयातीतः त्वं मन्त्रत्रयातीतः त्वं मूलाधारेष्ठितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूरभुवस्वरो आदिपुरुषाय वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसिताम् कारेण रुद्धाम् एतत्तवमनुस्वरूपाम् ककारः पूर्वरूपाम् अकारो मध्यमरूपाम् अनुस्वारस्यान्त्यरूपाम् बिन्दुरुत्तररूपाम् नादः सन्धानम् संहिता सन्धिः सहिता गणेशविद्या गणकर्षिः निरीक्षितगायत्री छन्दः गणपतिर्देवता ॐ गङ्गापतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो रणन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रसं हस्तैर्विभ्राणामुषकध्वजा रक्तं लम्बोदरं स्वरूपं कर्णकं रक्तमाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं रक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकीर्ते पुरुषात्परम् एवं ध्यायति यो नित्यं प्रयोगी योगिनां वरः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय गजन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमुद्भवे